इदं बृहस्पते नमः। एतानि बृहस्पत्यानि बृहस्पते नमः। एतानि बृहस्पते नमः। इदमात्मन्यं बृहस्पते नमः। इदमधुनं शुक्राय नमः। ॐ अनाप्त परिसुतो रसं ब्रह्माणां पतिरथ चन्द्रं सोमं प्रजापतिरिन्द्रं शुक्रमध्येन्द्रसेन्द्याय पयोपतिं मनुं मेधानि पाजानि वर्ग शुक्राय नमः। इदं गुरुपादमो शुक्राय नमः। दानगुरुपदान शुक्राय नमः। एक पुष्पांजलि शुक्राय नमः। इदमक्षरमोसलिशहाय नमः। ॐ सन्नो देवीरभिष्टायापि समुदिति संजरवि सुमन्तुनाथ एतानि पादानि गर्गसलिशहाय नमः। एतानि पुष्पाणि सलिशहाय नमः। इदं दुर्वादनं सलिशहाय नमः।